शाश्वतीं प्रणम्यादौ शान्तिकार्यार्थसिद्धये। କମଳ ପୁସ୍ତକ କମଳ ଭଳି ପବିତ୍ରତା ଏବଂ କୋମଳତାର ଦେବତା ପୁଣ୍ଡରୀକାକ୍ଷ। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षो मङ्गलाय तनो हरिः। ସୃଷ୍ଟିକର୍ତ୍ତା, ନିର୍ମାଣକର୍ତ୍ତା ଭଗବାନ ବ୍ରହ୍ମାଙ୍କୁ ଆବାହନ କରୁ। ॐ त्वं वै चतुर्मुख ब्रह्मा सत्यलोक पितामहः आगच्छ मण्डलेऽस्मिन् मम सर्वार्थसिद्धये। ପାଳନକର୍ତ୍ତା ଦେବତା ଭଗବାନ ବିଷ୍ଣୁଙ୍କୁ ଆବାହନ କରିବା। ॐ सारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रितवरदं वन्दे शिवं शङ्करम्। ମୃତ୍ୟୁ ବନ୍ଧନରୁ ଉଠି ଉର୍ଦ୍ଧ୍ୱକୁ ଗତି କରିବାର ଭଗବାନ ତ୍ର୍ୟମ୍ବକଙ୍କୁ ଆବାହନ କରିବା। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृत।